श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः। या देवी श्रूयते नित्यं विबुधैर्वेदपारगैः सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। द्वारम् इत्यादौ विधेहि इति शब्द अध्याहारः। ननु ज्ञानार्थत्वात् शब्दस्य अर्थम् अविज्ञाय शब्द अध्याहार असंभवात् शब्दस्य अर्थम् अविज्ञाय शब्द अध्याहार असंभवात् अर्थाध्याहारः एव युक्तः इति चेन्न पदविशेषजन्य पदार्थोपस्थितेः शाब्दज्ञाने हेतुत्वात् अन्यथा घटः कर्मत्वमानेन कृतिः इत्यत्रापि शाब्दज्ञान प्रसंगात् इति स्मरणः। अस्तु, एकः गुरुः अस्ति, गृहस्य अन्तः गुरुः अस्ति, छात्रः आगच्छति, तदा अन्तः प्रविशति, तत्र विद्यमानः तत्र गुरुः वदति द्वारम् इति वदति। शिष्यः जानाति द्वारं पिधेहि इत्यर्थः। कथं जानाति सः इत्युक्ते पदजन्य पदार्थोपस्थितिः तत्र कार्यं शब्दबोधः इति। पदजन्य पदार्थोपस्थितिः इत्युक्ते कः भवति? यदा द्वारपदेन द्वारस्य उपस्थितिः भवति, द्वितीय द्वारम् इति द्वितीय कर्मत्वस्य उपस्थितिः भवति, तदनन्तरं विधानकर्मणः स्मरणं भवति, अनन्तरं पदस्य विधानपदस्य अध्याहारः तत्र भवति, आख्यातेन तत्पदेन कृतेः उपस्थितिः तत्र भवति, ततः शब्दबोधः इति षट्क्षणाः तत्र वर्तन्ते। शब्दबोधः षष्ठमक्षरे एव शब्दबोधः भवति। यदि कश्चन वदति द्वारमिति द्वितीया वर्तते चेत् तत्र द्वारकर्मत्वं विधानं कृते वर्तते खलु। विधानकृतिः इत्युक्ते जानाति वा? द्वारकर्मत्वं विधानकृतिः सोऽपि अर्थं जानाति वा? अत्रापि द्वारमेव अस्ति, अत्रापि कर्मत्वमेव अस्ति, अत्रापि कृतिरेव अस्ति, अत्रापि विधानमेव अस्ति। तयोः भेदः किञ्चित् नास्ति, किन्तु प्रथमवाक्येन द्वारम् इत्युक्ते एव अस्माकं तत्र शब्दबोधः भवति, किन्तु द्वितीयवाक्येन द्वारं पिधानं द्वारकर्मत्वं विधानकृतिः इत्युक्ते अपि वाक्यानां समूहे स्थिते अपि तत्र पदानां समूहः वर्तते चेदपि तत्र अस्माकं शब्दबोधः न भवति। यतः यद्यपि उभयत्र अर्थोपपत्तिः समाना एव, अर्थे तु भेदः नासीत्। द्वारमेव द्वितीया कर्मत्वं द्वितीयाविभक्तेः कर्मत्वं कर्मत्वमेव, विधानस्मरणमेव, विधानकृतो एव अपेक्षते। अत्र तु अर्थोपपत्तिः तत्र समाना एव। यदि द्वारम् इति वदामः द्वारकर्मत्वम् अथवा विधानकृतिः इति वदामः, द्वयोः स्थाने अर्ध उपपत्तिः समाना एव वर्तते, किन्तु प्रथमवाक्यमेव शब्दबोधजनने समर्थः अस्ति, द्वितीयवाक्यं शब्दबोधजननं न करोति। अतः किम् अत्र चिन्तनीयं? द्वारनिष्ठकर्मत्वनिरूपक अम्पदस्य प्रयोगः तत्र आवश्यकम्। द्वारम् इत्युक्ते द्वारं पिधेहि इति शब्दः। यदि द्वारकर्मत्वम् इति वदामः, द्वारम् इत्युक्ते द्वारकर्मत्वमेव, किन्तु द्वारकर्मत्वम् इति वदामः चेत् शब्दपदः भवति वा? न भवति। अतः द्वारशब्दानन्तरं द्वारपदानन्तरम् अम्पदस्य प्रयोगः अतीव आवश्यकः वर्तते, न तु कर्मत्वपदस्य तत्र आवश्यकता। इयम् एव आकाङ्क्षा उच्यते। अतः पदज्ञानजन्य
पदार्थ उपस्थितिः अत्र पदविशेष इति वदामः खलु पदज्ञानजन्यपदार्थोपस्थितिः एवं न वदामः इदानीं किं वदामः पदविशेषज्ञानजन्यपदार्थ उपस्थितिः इति वदामः एवं विशेषः इत्युक्ते किं पदविशेषज्ञान पद पदज्ञानजन्यपदार्थोपस्थितिः नास्ति पदविशेषज्ञानजन्यपदार्थोपस्थितिः अत्र विशेषः नाम किं वर्तते आकाङ्क्षा योग्यता सन्निधिः इति तृतीय विशिष्टम् अत्र भवति अत एव ग्रन्थकारेण किमुक्तं भवति पदविशेषजन्यपदार्थोपस्थितेः सद्धज्ञाने हेतुत्वात् अन्यथा घटः कर्मत्वम् आनयनं घटकर्मत्वम् आनयनं कृतिः इत्यत्रापि सार्थज्ञानं प्रसङ्गते यदि एवम् आकाङ्क्षा योग्यता सन्निधिः एतत्रे विशिष्टं न भवति तेषाम् आवश्यकता नास्ति इति चेत् द्वारकर्मत्वं पिधानकृतिः इत्यत्रापि शाब्दबोधः स्यादेव किन्तु अत्र न शाब्दबोधः भवति किन्तु प्रभाकरमतं किं प्राभाकरमतं मीमांसकाः ते किं वदन्ति शाब्दबोधे पदपदार्थोपस्थितिः न कारणं किन्तु पदार्थ उपस्थितिरेव कारणम् पदपदार्थोपस्थितिः वा पद पदजन्य पदविशेषज्ञानजन्यपदार्थोपस्थितिः वा एवमादि न कारणं किन्तु पदार्थ उपस्थितिः पदस्य अर्धस्य उपस्थितिरेव तत्र कारणम् इति तेषाम् आसीत् द्वारम् इत्युक्तौ विदेहि इति पदाध्याहारः न भवति किन्तु विधानरूप अर्थाध्याहारः एव इति तेषाम् किं वर्तते द्वारम् इत्युक्ते विदेहि इति पदाध्याहारः न भवति वयं वदामः नैयायिकाः किं वदामः विदारा इति स्मरणं भवति तदनन्तरं तस्य पिदेहि इति पदाध्याहारः भवति इति पिदेहि इति पदाध्याहारः नास्ति किन्तु पिधानरूपम् अर्थ अध्याहारः अस्य अर्थः पिधानरूपम् एवमेव भवति पदार्थ उपस्थितेः एव कारणं पदार्थोपस्थितिः तत्र न कारणं भवति कदापि इति प्राभाकरः तन्निरसनार्थमेव नैयायिकानाम् एवं वदन्ति द्वारम् इत्यादौ पिदेयः इति शब्दाध्याहारः एव यदि केवलपदार्थोपस्थितिः प्रत्यक्षादिना उपस्थितानां पदार्थानां पदज्ञानं विनापि शाब्दबोधः स्यात् यदि प्रत्यक्षादीनाम् आवश्यकता एव नास्ति प्रत्यक्षादिना उपस्थितानां पदार्थानां तत्र पदज्ञानं विनापि शाब्दबोधः स्यात् पदस्य आवश्यकता एव न भवति यदि पश्यामः शब्दबोधः स्यात् किञ्चित् पश्यामः प्रत्यक्ष अनुमानादिग्रह उपमादिना यदि किञ्चित् पश्यामः तस्य शब्दबोधस्य आवश्यकता एव नास्ति खलु इत्युक्ते पदाभावात् पदजन्यपदार्थोपस्थितिः नास्ति तत्र पदः नास्ति इति चेत् तत्र पदजन्यपदार्थोपस्थितिः अपि नास्ति यदि पदः अस्ति चेदेव पदजन्य पद अर्ध उपस्थितिः तदनन्तरं भवति स्मरणीयम् अन्यथा न भवति अतः एव शाब्दबोधः अत एव पदाभावात् शाब्दबोधः न भवति यदा पदः भवति इति चेदेव तत्र शाब्दबोधः द्वारम् इत्युक्ते पिबेहि इति शब्दस्य अध्याहारः शब्दस्य अध्याहारः न तु अर्धस्य अध्याहारः पिबेहि द्वारम् इत्युक्ते पिबेहि इति शब्दस्यैव स्मरणं भवति तदनन्तरमेव तस्य शब्दस्य प्रयोगे अस्माभिः उक्तं खलु तत्र द्वितीयक्षणे किं भवति आख्यातेन पिधानकर्मणः स्मरणं भवति स्मरणानन्तरं किं भवति पदस्य अध्याहारः भवति पदस्य अध्याहारानन्तरम् आख्यातेन तत्र स्थित आख्यातेन कृतेः उपस्थितिः तदनन्तरमेव शाब्दबोधः षष्ठमक्षरे इत्युक्तमेव खलु एवं नैयायिकानां वादः न तु पिधानरूप अर्थाध्याहारः शब्दाध्याहारः एव इति नैयायिकानां मतमस्ति प्राभाकरमतं किं वदति तेषां शब्दस्य अर्थज्ञानफलकत्वात् अर्थं बुद्ध्वा वाक्यरचना इति नियमेन अर्थं बुद्ध्वा एव वाक्यरचना कर्तव्या इति नियमेन अर्थानुसन्धानं विना शब्दानुसन्धानस्य असम्भवेन अर्थ अनुसन्धानं विना
शब्द अनुसंधानं न भवति इति प्रथमतः अर्धाद्याहारः एव युक्तः एवं स्वीकृते एव लाघवमपि भवेत् तस्य स्मरणम् इति उक्तं तस्य अध्याहारः इत्युक्तम् आख्यातस्य कृतेः इत्युक्तं ततः शब्दबोधः एवमादीनि न चिन्तयामि यदि पदार्थोपस्थितिः इति वदामः पदः अस्ति चेत् अर्ध अध्याहारः भवति पदार्थोपस्थितिः भवति अतीव लाघवं भवति खलु किमर्थम् एतत् सर्वम् इति प्राभाकरम् नैयायिकमतम् अर्धं बुद्ध्वा वाक्यरचना वयमपि स्वीकुर्मः किन्तु अर्धबोधार्थं तत्र प्रथमं शब्दस्य आवश्यकता भवति वा न वा यदि शब्दः एव नश्यते कस्य अर्थबोधः भवति कस्य पदस्य अर्थं वदामः अतः अर्थबोधार्थमपि प्रथमं शब्दः एव अपेक्षितः भवति विना शब्दं तु अर्थबोधं कथं भवति इति नैयायिकानां वादः यदि तदापि अर्थबोधः भवेत् चेत् विना शब्दमेव अर्थबोधः भवति चेत् यदा सौम्यायां वयं वदामः एवम् अर्थबोधः भवति चेत् शब्दानाम् आवश्यकता किमर्थं शब्दानाम् आवश्यकता एव नास्ति खलु शब्दं विना एव अर्थबोधः स्यात् चेत् इति नैयायिकानां वादः यदि घटकर्मत्वम् आनेन कृतिः इत्यत्रापि अन्यथा शब्दबोधः स्यात् शब्दानाम् आवश्यकता नास्ति इति चेत् घटकर्मत्वम् आनेन कृतिः इति वदामः चेत् तस्य शब्दबोधः स्यात् अर्थः एव खलु अपेक्षितः घटः अस्ति कर्मत्वम् अस्ति आनयनम् अस्ति कृतिः अस्ति अर्थः अस्ति खलु तत्र शब्दबोधः भवति वा तदा घटनिष्ठकर्मत्वनिरूपक आनयनानुकूल कृतिमान इति बोधस्तु घटम् आनय इति यदि वदामः तदेव खलु सिद्ध्यते घटकर्मत्वम् आनयन कृतिः इत्युक्ते न कोऽपि जानाति एवं घटम् आनय इत्युक्ते एव सः जानाति अतः समानार्थकत्वेपि उभयत्रापि घटः एव अस्ति कर्मत्वार्थं द्वितीया एव अस्ति आनयनम् एव अस्ति कृतिरेव अस्ति किन्तु तत्र घटकर्मत्वम् आनय कृत्वा तु स्वार्थबोधः न भवति किन्तु घटम् आनय इति वदामः चेत् एकैव वाक्येन शब्दबोधः सिद्ध्यते अतः वयं किं वदामः समानार्थकत्वेपि एकविधपदघटितवाक्यं सार्धपदबोधजनकम् अन्यद् अन्यपदघटितः न सार्धबोधजनकः किमर्थं न भवति अत्र नियामकः कः एकविधानघटितपदानां शब्दबोधः भवति घटम् आनय इत्युक्ते शब्दबोधः भवति घटकर्मत्वम् आनयनकृतिः इत्युक्ते शब्दबोधः न भवति किमर्थम् अत्रापि आनयनं तत्रापि आनयनम् अत्रापि घटः अत्रापि घटः किमर्थं शब्दबोधः न भवति इत्युक्ते तत्र नियामकं तु आकाङ्क्षा योग्यता सन्निधिः इति तृतीयमिति एतद् विशेषमेव तत्र वर्तते अत एव वयं वदामः पदविशेषज्ञानेन उपस्थिताः चेदेव तदा च अर्थः यदि पदविशेषज्ञानेन उपस्थिताः चेदेव शब्दबोधः अन्यथा चेत् शब्दबोधः न भवति तस्मात् अर्थाद्याहारपक्षः न युक्तः पदाद्याहारपक्षः अस्माभिः स्वीकर्तव्यः पदाद्याहारात् एकक्षणपूर्वम् अर्थस्मरणं भवत्येव ततः पदाद्याहारः अर्धस्य उपस्थितिः शब्दबोधः इत्येव क्रमः उचितः यद्यपि क्षणद्वयम् अधिकं भवति गुरुत्वं भवति तदापि प्रामाणिकविलम्बात् युक्तत्वादपि तत् विलम्बः तु सोढव्यमेव अतः शब्दाद्याहारः इत्येव वक्तव्यं न तु अर्थाद्याहारः इति नैयायिकः। नमः सर्वेभ्यः श्रीगुरुभ्यो नमः।